अथ 46 सर्गः। ततोऽद्याम् पृथिवीम् चैव वीक्षमाणावनौकसः ददृशुः सन्ततौ बाणैर्भ्रातरौ रामलक्ष्मणौ दृष्ट्वेवोपरते देवे कृतकर्मणि राक्षसे आजगामाथ तम् देशम् स सुग्रीवो विभीषणः नीलश्च द्विविदो मैन्दः सुषेणः कुमुदोऽङ्गदः तूर्णम् हनुमता सार्धमन्वशोचन्त राघवौ अचेष्टौ मन्दनिश्वासौ शोणितेन परिप्लुतौ शरजालाचितौ स्तब्धौ शयानौ शरतल्पगौ निःश्वसन्तौ यथा सर्पौ निश्चेष्टौ मन्दविक्रमौ रुधिरस्रावदिग्धाङ्गौ तपनीया विवध्वजौ तौ वीरशयने वीरौ शयानौ मन्दचेष्टितौ शूथपैः स्वैः परिवृतौ बाष्पव्याकुललोचनैः राघवौ पतितौ दृष्ट्वा शरजालसमन्वितौ बभूवुर्व्यथिताः सर्वे वानराः स विभीषणाः अन्तरिक्षम् निरीक्षन्तो दिशः सर्वाश्च वानराः न चैनम् माययाच्छन्नम् ददृशो रावणिम् रणे तम् तु माया प्रतिच्छन्नम् माययैव विभीषणः वीक्षमाणो ददर्शाग्रे भ्रातुः पुत्रमवस्थितम् तमप्रतिमकर्माणमप्रतिद्वन्द्वमाहवे ददर्शान्तर्हितम् वीरम् वरदानाद्विभीषणः तेजसा यशसा चैव विक्रमेण च संयुतः इन्द्रजित्वात्मनः कर्म तौ शयानौ समीक्ष्य च उवाच परमप्रीतो हर्षयन् सर्वराक्षसान् दूषणस्य च हन्तारौ खरस्य च महाबलौ सादितौ मामकैर्बाणैर्भ्रातरौ रामलक्ष्मणौ नेमौ मोक्षयितुम् शक्या वेतस्मादिषु बन्धनात् सर्वैरपि समागम्य सर्षि सङ्घैः सुरासुरैः यत्कृते चिन्तयानस्य शोकार्तस्य पितुर्मम अस्पृष्ट्वा शयनम् गात्रैः स्त्रिया मायाति शर्वरी कृत्स्नेयम् यत्कृते लङ्का नदी वर्षास्विवाकुला सोऽयम् मूलहरोऽनर्थः सर्वेषाम् शमितो मया रामस्य लक्ष्मणस्यैव सर्वेषाम् च वनौकसाम् विक्रमा निष्फलाः सर्वे यथा शरदितो यदाः एवमुक्त्वा तु तान् सर्वान् राक्षसान् परिपश्यतः यूथपानपि तान् सर्वान् स्ताडयत्स च रावणिः नीलम् नवभिराहत्य मैन्दम् सद्विविदम् तथा त्रिभिस्त्रिभिरमित्रघ्नस्ततापपरमेषुभिः जाम्बवन्तम् महेश्वासो विद्ध्वा बाणेन वक्षसि हनूमतो वेगवतो विससर्ज शरान् दश गवाक्षम् शरभम् चैव तावप्यमितविक्रमौ द्वाभ्याम् महावेगो विव्याधयुधिरावणिः गोलाङ्गूलेश्वरम् चैव वालिपुत्रमथाङ्गदम् विव्याध बहुभिर्बाणैस्त्वरमाणोऽथ रावणिः तान् वानरवरान् भित्त्वा शरैरग्निशिखोपमैः ननादबलवांस्तत्र महासत्त्वः स रावणिः तानर्दयित्वा बाणौघैस्त्रासयित्वा च वानरान् प्रजहास महाबाहुर्वचनम् चेदमब्रवीत् शरबन्धेन घोरेण मया बद्धौ च मुमुखे सहितौ भ्रातरावेतौ निशामयत राक्षसाः एवमुक्तास्तु ते सर्वे राक्षसाः कूटयोधिनः परम् विस्मयमापन्नाः कर्मणा तेन हर्षिताः विनेदुश्च महानादान् सर्वे ते जलदोपमाः हतो राम इति ज्ञात्वा रावणिम् समपूजयन् निष्पन्दौ तु तदा दृष्ट्वा भ्रातरौ रामलक्ष्मणौ वसुधायाम् निरुच्छ्वासौ हतावित्यन्वमन्यत हर्षेण तु समाविष्ट इन्द्रजित्समितिञ्जयः प्रविवेश पुरीम् लङ्काम् हर्षयन् सर्वणैरृतान् रामलक्ष्मणयोर्दृष्ट्वा शरीरे सायकैश्चिते सर्वाणि चाङ्गोपाङ्गानि सुग्रीवम् भयमाविशत् तमुवाच परित्रस्तम् वानरेन्द्रम् विभीषणः स बाष्पवदनम् धीरम् शोकव्याकुललोचनम् अलम् त्रासेन सुग्रीव बाष्पवेगो निगृह्यत एवम् प्रायाणि युद्धानि विजयो नास्ति नैष्ठिकः
सभाग्यशेषतास्माकम् यदि वीर भविष्यति मोहमेतौ प्रहास्येते महात्मानौ महाबलौ पर्यवस्थापयात्मानमनाथम् माम् च वानर सत्यधर्माभिरक्तानाम् नास्ति मृत्युकृतम् भयम् एवमुक्त्वा ततस्तस्य जलक्लिन्नेन पाणिना सुग्रीवस्य शुभे नेत्रे प्रममार्ज विभीषणः ततः सलिलमादाय विद्यया परिजप्य च सुग्रीवनेत्रे धर्मात्मा प्रममार्ज विभीषणः विमृज्य वदनम् तस्य कपिराजस्य धीमतः अब्रवीत्कालसम्प्राप्तमसम्भ्रान्तमिदम् वचः न कालः कपिराजेन्द्र वैक्लव्यमवलम्बितुम् अतिस्नेहोऽपि कालेऽस्मिन्मरणायोपकल्पते तस्मादुत्सृज्य वैक्लव्यम् सर्वकार्यविनाशनम् हितम् रामपुरोगाणाम् सैन्यानामनुचिन्तय अथवा रक्ष्यताम् रामो यावत् संज्ञा विपर्ययः लब्धसंज्ञौ हि काकुत्स्थौ भयम् नौ व्यपनेष्यतः नैतत्किञ्चन रामस्य न च रामो मुमूर्षति न ह्येनम् हास्यते लक्ष्मीर्दुर्लभायागतायुषाम् तस्मादाश्वासयात्मानम् बलम् चाश्वासयस्वकम् यावत् सैन्यानि सर्वाणि पुनः संस्थापयाम्यहम् एते हि फुल्लनयनास्त्रासादागतसाध्वसाः कर्णे कर्णे प्रकथिता हरयो हरिसत्तमा माम् तु दृष्ट्वा प्रधावन्तमनीकम् सम्प्रहर्षितम् त्यजन्तु हरयस्त्रासम् भुक्तपूर्वा विवस्रजम् समाश्वास्यतु सुग्रीवम् राक्षसेन्द्रो विभीषणः विद्रुतम् वानराणीकम् तत्समाश्वासयत् पुनः इन्द्रजित्तु महामायः सर्वसैन्यसमावृतः विवेशनगरीम् लङ्काम् पितरम् चाभ्युपागमत् तत्र रावणमासाद्य अभिवाद्य कृताञ्जलिः आचचक्षे प्रियम् पित्रे निहतौ रामलक्ष्मणौ उत्पपात ततो हृष्टः पुत्रम् च परिषस्वजे रावणो रक्षसाम् मध्ये श्रुत्वा शत्रूनिपातितौ उपाघ्राय च तम् मूर्ध्नि पप्रच्छ प्रीतमानसः पृच्छते च यथा वृत्तम् पित्रे तस्मै न्यवेदयत् यथा तौ शरबन्धेन निश्चेष्टौ निष्प्रभौ कृतौ सहर्षवेगानुगतान्तरात्मा श्रुत्वा गिरम् तस्य महारथस्य जहौज्वरम् दाशरथेः समुत्थम् प्रहृष्टवाचाभिननन्दपुत्रम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 46 सर्गः।